अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। उपराष्ट्रपतिपदनिर्वाचनात् प्राक् भाजपा इत्येतस्य दलस्य सांसदानां कार्यशाला अद्य संसत् परिसरे स्यात् समायोजिता। प्रधानमन्त्री नरेन्द्र मोदी कार्यशालायाः उपवेशने भवेत् सम्मिलितः। प्रधानमन्त्री नरेन्द्र मोदी अथ फ्रांस देशस्य राष्ट्रपतिः इमैनुअल मैक्रों इत्येषः दूरभाषमाध्यमेन द्विपक्षीयसम्बन्धानां प्रगतिमभिलक्ष्य कृतवन्तौ संवादम्। यूक्रेन संघर्षस्य शीघ्रमन्तं भवेत् एतदर्थं क्रियमाणेषु प्रयासेषु समाचरिता चर्चा। उत्तरकाशीस्थलस्य नौगांव क्षेत्रे मेघस्फोटकारणेन निवासस्थानेषु अवकर दुष्प्रभावः। सहायताकार्याणि प्रवर्तमानानि। पंजाब राज्ये तावत् जलौघेन 46 जनानां मृत्युः। तत्रैव दिल्ल्यां यमुना नद्याः जलस्तरे अल्पता समङ्कितं गता। प्रवर्तमानवर्षस्य अन्तिमं पूर्ण चन्द्रग्रहणम् अद्य। भारतं समेत्य जगतः 85% जनसंख्या ब्लड मून इत्येतं रक्तचन्द्रं नयनगोचरी कुर्यात्। क्रीडावार्तायां राजगीर स्थले अनुवर्तमाने एशिया कप हॉकी इत्येतस्याः प्रतियोगितायाः निर्णायिका स्पर्धा अद्य स्यात् समायोजिता। भारत दक्षिण कोरिया देशयोः मध्ये समाचर्येत जयपरः संघर्षः। वार्ताः विस्तरेण। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प पक्षतः प्रकाशितायाः प्रशंसायाः अनन्तरं प्रधानमन्त्री नरेन्द्र मोदी स्वीयां प्रतिक्रियां प्रकटितवान्। अथ सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् राष्ट्रपतेः ट्रम्प इत्येतस्य भावनानाम् अथ अस्माकं सम्बन्धानां स्वीकारात्मकमूल्याङ्कनस्य अहं हृदयेन प्रशंसां करोमि। अथ तदीयं पूर्णतया समर्थनं करोमि। भारतस्य संयुक्तराज्य अमेरिका देशस्य च मध्ये एका अत्यन्त स्वीकारात्मिकी दूरदर्शिनी व्यापिकी अथ वैश्विकी रणनीतिकसहभागिता अस्ति। तावत् संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रशंसां कुर्वन् उक्तवान् यत् प्रधानमन्त्री नरेन्द्र मोदी एकः महान् प्रधानमन्त्री अस्ति। डोनाल्ड ट्रम्प इत्येषः इतोपि उक्तवान् यत् असौ सदैव प्रधानमन्त्रिणः नरेन्द्र मोदिनः मित्रत्वेन स्थास्यति। ट्रम्प इत्येषः कथितवान् यत् प्रधानमन्त्रिणा मोदिना समं तदीयः सुष्ठु सम्बन्धः अस्ति। अत्रान्तरे भारत संयुक्त राज्य अमेरिका देशयोः मध्ये विशेष सम्बन्धानाम् अपि उल्लेखम् असौ कृतवान्। प्रधानमन्त्री नरेन्द्र मोदी फ्रांस देशस्य राष्ट्रपतिना इमैनुअल मैक्रों इत्यमुना समं दूरभाषिकं संवादं कृतवान्। अत्र क्रमे उभौ नेतारौ द्विपक्षीय सहयोगे जातायाः प्रगतेः समीक्षां कृतवन्तौ। अनेन सहैव पारस्परिक सम्बन्धानां मूल्याङ्कनमपि समाचरितम्। तदनु उभौ नेतारौ यूक्रेन देशे प्रचल्यमानं संघर्षं शीघ्रमेव समापयितुं विभिन्नेषु अन्ताराष्ट्रिय क्षेत्रीय प्रसङ्गेषु चर्चां साधितवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रपतिभवने राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्यां मिलितवान्। राष्ट्रपतिभवनपक्षतः एतस्य मेलनस्य छायाचित्राणि सामाजिके सञ्जालपटले एक्स इत्यत्र संविभाजितं गतानि। उपराष्ट्रपतिपदनिर्वाचनात् प्राक् भाजपा इत्येतस्य दलस्य सांसदानां कार्यशाला अद्य संसत् परिसरे समायोजिता स्यात्। द्विदिवसीयायाम् एतस्यां कार्यशालायां प्रधानमन्त्री नरेन्द्र मोदी सम्मिलितः भविष्यति। तावत् श्वः अर्थात् सोमवासरे राष्ट्रियजनतान्त्रिकसंयुतेः सांसदेभ्यः उपराष्ट्रपतिपदनिर्वाचनाय प्रशिक्षणं प्रदास्यते। अवधेयं यत् उपराष्ट्रपतिपदाय निर्वाचनं सेप्टेम्बर् मासस्य 9 दिनाङ्के भविष्यति। एतस्यां कार्यशालायाम् अनेकानि सत्राणि आयोजितानि भविष्यन्ति यत्र दलस्य इतिहासे विकासे च चर्चया सममेव सांसदानां कार्यकुशलता समेधनम् उद्दिश्य अपि विशेष प्रशिक्षणं प्रदास्यते।
सूचना प्रौद्योगिकी मंत्री अश्विनी वैष्णवः गतदिने वस्तुसेवाकरमानेषु जातानि संशोधनानि अभिलक्ष्य पत्रकारसम्मेलनं कृतवान्। अत्रावधौ असौ कथितवान् यत् कांग्रेस दलस्य समयः भिन्नः आसीत्, परं च साम्प्रतं भारतम् आत्मनिर्भरतायाः दिशि अग्रे संवर्धमानं भवति इति। असौ अग्रे कथितवान् यत् अधुना देशः प्रत्येकस्मिन् क्षेत्रे प्रगतिं करोति। एतेन सहैव केन्द्रीयमन्त्री सम्प्रार्थितवान् यत् देशवासिभिः स्वदैशिकवस्तूनां प्रयोगः करणीयः इति। कांग्रेस की वो पुरानी चीजों को आप भूल जाइए, वो युग बीत गया। अब समय है जिसमें आत्मनिर्भर भारत बन रहा है, जिसमें स्वदेशी का सम्मान बढ़ रहा है, लोग स्वदेशी को अपना रहे हैं और बड़े चाव से अपना रहे हैं, बड़े गौरव के साथ अपना रहे हैं। मैं आप सबसे भी निवेदन करूंगा अपने अपने जीवन में यथासंभव स्वदेशी वस्तुओं का उपयोग करें। प्रवर्तमानवर्षस्य अन्तिमं द्वितीयं च पूर्णचन्द्रग्रहणम् अद्य भवति। तावत् भारतं समेत्य जगतः 85% जनसंख्या ब्लड मून इत्येतं रक्तचन्द्रं नयनगोचरी कुर्यात्। चन्द्रग्रहणं हि एतत् अद्य रात्रौ 8:50 रात्रौ एव 26:01 यावत् भवेत् इति। क्रीडावार्तायां बिहारराज्यस्य राजगीरस्थले अनुवर्तमानायाः हॉकी एशिया कप इत्येतस्याः प्रतियोगितायाः अन्तिमे चतुष्कस्तरीये स्वीये तृतीये अन्तिमे च द्वन्द्वे भारतेन चीन दलं पराजितम्। प्रतियोगितायाः निर्णायकचक्रे च स्वीयं स्थानं सुनिश्चितम्। एतस्मिन् प्रतियोगिताक्रमे अद्य भारत दक्षिण कोरिया देशयोः मध्ये निर्णायकचक्रीया स्पर्धा खेलिता स्यात्। भारतीयं दलं तावत् चतुर्थवारम् एशिया हॉकी इत्येतां प्रतियोगितां जेतुं सर्वात्मना प्रयतेत। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः सेप्टेम्बर मासस्य 5 दिनाङ्के भारत प्रशासनस्य उच्चशिक्षामन्त्रालयद्वारा घोषितान् ऐषमः राष्ट्रिय शिक्षक पुरस्कारान् प्रदत्तवती। एतेषु पुरस्कारप्राप्तकर्तृषु 66 शिक्षकेषु नवदिल्लीस्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य शैक्षणिक परियोजना प्रकाशनानुभागस्य संयुक्तनिदेशकः प्रोफेसर गणेश तिम्मण् पंडित इत्यसौ अपि पुरस्कृतः जातः। संस्कृत शिक्षाम् आधुनिक प्रविधिना संयोजयितुं शिक्षणक्रमे नवाचारं च समानेतुं प्रोफेसर पंडितस्य भूमिका उल्लेखनीया अस्ति। गणेश ति पंडितः ICT इत्याधारितेन शिक्षणान्वेषण इंटरैक्टिव ब्लॉग गूगल मीट इत्येतेषां माध्यमेन शिक्षाम् अधिकप्रभावित्वेन विहितवान्। असौ BEd अर्थात् शिक्षाशास्त्रे प्रवेशमूल्याङ्कनार्थं नवपद्धतीनां विकासम् अभिलक्ष्य अनेकानि अन्यानि अपि महनीयानि कार्याणि कृतवान्। एतस्मै प्रतिष्ठित शिक्षक सम्मानेन सम्मानितं गताय प्रोफेसर गणेश तिम्मण् पंडिताय DD न्यूज़ वाहिनी पक्षतः शुभकामनाः। आयान्तु प्रोफेसर गणेश तिम्मण् पंडितस्य संस्कृत क्षेत्रे कृतम् उल्लेखनीयं योगदानम् अभिलक्ष्य निर्मितं लघु दृश्यांकनम् अत्र अवलोकयन्तु। ज्ञान की ज्योति जलाने वाली, विद्यार्थियों के जीवन को दिशा देने वाली, संस्कृत शिक्षा के प्रति समर्पण का प्रतीक है प्रोफेसर गणेश तिम्मण्णा पंडित। केंद्रीय संस्कृत विश्वविद्यालय में प्रोफेसर के रूप में उन्होंने शिक्षा शास्त्री प्रथम एवं द्वितीय वर्ष के छात्रों के लिए शैक्षणिक सामग्री विकसित की। शिक्षण, शोध और मार्गदर्शन के इस अद्भुत समर्पण के लिए प्रोफेसर गणेश तिम्मण्णा पंडित को राष्ट्रीय पुरस्कार 2025 से सम्मानित किया जाता है। प्रियाः वीक्षकाः, संस्कृत संवलेसस्य साप्ताहिकस्य वार्तावली इत्येतस्य कार्यक्रमस्य पुनः प्रसारणं भवन्तः अद्य प्रातः 7:30 द्रष्टुं शक्नुवन्तु। पश्यन्तु, तावत् सम्बद्धं प्रचालचलचित्रं हि एतत्। मणैवाभिपद्यते अंगं हरे फुलकभूषणमाश्रयन्तीं भृङ्गाङ्गने विमुकुलाभरणं तमालम् आङ्गीकृता अखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय।
एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।